सुरार्चितपदाब्जं तं समस्तभुवनेश्वरं स्वपन्तं सर्वदा भूमौ महाभूतं नमाम्यहं। सुनिक्षिप्तमधोवक्त्रं देवैर्भूमावजाज्ञया सर्वमङ्गलदातारं वासुदेवं नमाम्यहं। प्रवर्धमानं सततं शोभनगृहवासिनं परिवर्तनशीलं तं वन्देऽहं गृहभूतये। श्रीशोधीशो सुगेहेशो भाग्यदो भूतिदायकः गोत्रपालः क्षेत्रपालः पशुपालो वसुप्रदः सौख्यदशुभदशर्मा सर्वमङ्गलकारकः भुक्तिमुक्तिप्रदः श्रेष्ठः सर्वलोकहितङ्करः गृहाध्यक्षो वनाध्यक्षो दुर्गाध्यक्षो पुराधिपः ग्रामाधिवासी शैलेशो राष्ट्रधारी प्रजापतिः जलस्थानप्रियो हृद्यो देवायतनशङ्करः प्रपन्नार्तिहरः पूज्यः प्रसन्न शरणोदयः त्रिलोकात्मा विश्वमूर्तिर्नित्यो भुवनमोदकः ब्रह्माण्डनायको वन्द्यो ब्रह्मेशानः हरिप्रियः अगिंशीर्षो अनिलवक्त्रो आदित्यम्बुदाधिपनेत्रः जयन्तादित्यकर्णोऽसौ सोमार्कभुजरञ्जितः महेन्द्रचरकोरस्को पृथ्वीधरार्यमास्तनः सत्याधिदेव बाहुश्च रुद्राधिकरमण्डितः अजहृद्वरुणो रुश्च मित्रोदर विराजितः पितृङ्घ्रियुगलोपेतः सुग्रीवचरणस्तथा 81पदोत्पन्नः चतुष्षष्टिपदस्तथा भूयिष्ठशतपदाभिधो वरः ग्रामार्वर्णहितो भद्रो क्षेत्रार्वणवशी तथा गृहार्वणनिरूप्योऽसौ दिगर्वणप्रभावितः प्राचीमुखो वारुणास्यो कदाचिद्दक्षिणोन्मुखिः कौबेरीमुखवर्ती च यथा कालप्रवर्तकः कुक्षिस्थशङ्कुप्रणयी ध्वजाय शुभकृत्तथा गजाय सुखिदायी च सिंहाय जयदायकः वृषभाय प्रियश्चैवेतराय विप्रियस्तथा वृषभाय प्रियश्चैवेतराय विप्रियस्तथा प्राचीस्नायी वह्निपाको याम्यशायी जलाशनः नैऋतिस्थहेतिधानो वायवीयपशुप्रभुः धनेशदिग्धनागारो ईशान्यार्चनतत्परः ग्रहमित्रो दिक्षतिश्च तारानुगुणवर्तनः सुतिथिव्रतानुकूली शुभराशिविवर्धनः शकारसप्तशः
षकारः सप्तक श्रेष्ठः स्थिरलग्नवशी तथा शुभवासरपूज्यश्च पञ्चभूतहितागतिः पाञ्चालादिकवाटश्च दिग्द्वारशोभितः भूषायानिरतः श्रीमान् भूशुद्धिप्रियदायकः शल्यान्मूलप्रीतश्च स्वादोदनिधिप्रदः वह्न्यादिपञ्चकोन्मुक्तो वरदः सुमुहूर्तकः सद्वृक्षनिर्मितद्वारो सत्कर्मपरितोषितः अक्षयानन्दजनकः पुत्रपौत्रादिवर्धकः कालप्रियः कालनाथः कालोपासनतत्परः आद्यन्तरहिताश्चायं नित्यवृद्धिपरायणः सत्ययुगसमुत्पन्नो विधिज्ञः सत्यधर्मविद् वास्तुदेवः श्रेष्ठो महाबलसमन्वितः गुडान्नादो दोषहारी शान्तिकर्मप्रियो गुणी नित्यस्वापविलोलश्च भुवनमङ्गलकारकः प्रातरुत्थाय प्रयतः पठेत् श्रद्धयान्वितः नामानि इमानि दिव्यानि सर्वदा स सुखी भवेत् प्रत्यहं भक्तियुक्तः सन्नरो यदि स्मरेन्मुदा वास्तु पुरुषः सुप्रीतः सर्वकामप्रदो भवेत् सदाशिवेनोक्तमिदं राज्ञी वंश्येन पुण्यदं वास्तुनामशतं दिव्यं तोषयेज्जगतां विभुं सन्मङ्गलानि भवतु सन्मङ्गलानि भवन्तु।